इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचकः सुरेश चंद शर्मा आदौ मुख्य वार्ताः भारतेन अमेरिकापेक्षया अधिकानि सूच्यौषधानि जनेभ्यः प्रदाय नूतना ख्यातिः समधिगता प्रधानमन्त्रिणा नरेन्द्रमोदिना उपलब्धि मिमाम् अभिलक्ष्य प्रसन्नता प्रकटिता डॉक्टर हर्षवर्धनेन विज्ञापितं यत् द्वादश राज्येषु डेल्टा प्लस वेरिएंट इति कोरोना नूतन स्वरूपम् अभिलक्ष्य विशेषेण समवधानता प्रतिगृह्यते डॉक्टर रेड्डीज इति औषधोत्पादकोपक्रमेण 2D ऑक्सी डी ग्लूकोज इत्योषधेः उत्पादनं समारब्धम् रक्षामन्त्रिणा राजनाथ सिंहेन सीम मार्ग संगठनेन अष्टराज्येषु निर्मितानां 63 सेतूनां उद्घाटनं विहितम् विश्वस्य सर्वश्रेष्ठेषु 100 चिकित्सकीय महाविद्यालयेषु भारतस्य 6 महाविद्यालयाः सम्मिलिताः प्रियाः श्रोतारः कोविड 19 इत्यस्याः संक्रमणे वृद्धिः पुनः जायते एतदर्थं निवेद्यते यत् असावधानतां मा व्यवहरन्तु 18 वर्षात् अधिक वयोभिः सर्वैः जनैः सूच्यौषधम् अवश्यमेव स्वीकरणीयम् सममेव उपायत्रयस्य संकल्पं स्वीकृत्य सुरक्षिताः भवन्तु मुखावरकं सन्धारयन्तु सामाजिक दूरतां परिपालयन्तु पाणी पादं च यथासमयं प्रक्षालयन्तु औषधमपि समवधानतापि अथ वार्ताः विस्तरेण प्रधानमन्त्रिणा नरेन्द्रमोदिना सूच्यौषधाभियानस्य सम्यक् संचालने प्रयासरताः सर्वे जनाः वर्धापिताः प्रधानमन्त्री नरेन्द्रमोदी सूच्यौषधाभियाने भारतेन समधिगत महत्वपूर्ण उपलब्धौ प्रसन्नतां प्रकटितवान् अवधेयास्पदं यत् भारतेन साम्प्रतं यावत् 36,00,000+ 32 कोटिमितानि सूच्यौषधानि जनेभ्यः वितरितानि सन्ति एवञ्च भारतेन अमेरिकापेक्षया 33,00,000+ अधिकानि सूच्यौषधानि प्रदत्तानि श्रीमोदी ट्वीटर माध्यमेन प्रतिपादितवान् यत् भारते सूच्यौषधाभियानं जवीयस्या गत्या समनुष्ठीयते देशस्य सर्वेभ्यः जनेभ्यः निःशुल्कं सूच्यौषध प्रदानस्य प्रतिबद्धतां पुनः प्रतिपाद्य प्रधानमन्त्रिणा ते सर्वे जनाः प्रशंसिताः ये सूच्यौषधाभियानस्य सम्यक् सञ्चालने प्रयासरताः सन्ति डॉक्टर हर्षवर्धनेन विज्ञापितं यत् द्वादश राज्येषु डेल्टा प्लस वेरिएंट इति कोरोना नूतन स्वरूपम् अभिलक्ष्य विशेषेण समवधानता प्रतिगृह्यते केन्द्रीय स्वास्थ्य परिवार कल्याण मन्त्रिणा डॉक्टर हर्षवर्धनेन अद्य विज्ञापितं यत् कोरोना महामार्याः नूतन स्वरूपं डेल्टा प्लस वेरिएंट इति चिन्ता विषयो वर्तते अद्य नवदेहल्यां मन्त्री समूहस्य 39वें उपवेशनं सम्बोधयता हर्षवर्धनेन प्रतिपादितं यत् द्वादश राज्येषु इमं कोरोना नूतन स्वरूपं निध्याय विशेषेण सतर्कता प्रतिगृह्यते यत्र एतस्य प्रमाणानि समधिगतानि तेन एतदपि विज्ञापितं यत् वैज्ञानिकाः एतस्य नूतन स्वरूपस्य प्रभावोपरि अध्ययनरताः सन्ति कोविड संक्रमणस्य नूतन प्रकरणेषु नैयून्यं प्रतिपादयता डॉक्टर हर्षवर्धनेन भणितं यत् 14 राज्येषु प्रति 10 लक्ष जनसंख्यायां 100 इति न्यूनानि प्रकरणानि सम्प्राप्तानि केन्द्रीय स्वास्थ्य मन्त्रिणा विज्ञापितं यत् कोविड प्रतिरोधी सूच्यौषध विषये भारतं अमेरिकापेक्षया अग्रे संवर्धितम् तेन कथितं यत् देशे साम्प्रतं यावत् 36,00,000+ 32 कोटितोप्यधिकानि सूच्यौषधानि जनेभ्यः वितरितानि यत्र अमेरिकायां संख्या एषा 33,00,000+ 32 कोटिमिता वर्तते उपवेशनेऽस्मिन् केन्द्रीय नागर विमान मन्त्री हरदीप सिंह पुरी रसायन उर्वरक राज्यमंत्री मनसुख मंडाविया स्वास्थ्य राज्यमंत्री अश्विनी कुमार चौबे चापि समुपस्थिता आसन डॉक्टर रेड्डीज इति औषधोत्पादकोपक्रमेण 2D ऑक्सी डी ग्लूकोज इत्योषधेः उत्पादनं समारब्धम् सुविख्यातेन डॉक्टर रेड्डीज इत्योषधोत्पादकोपक्रमेण अद्य प्रभृति 2D ऑक्सी डी ग्लूकोज इत्योषधोत्पादनं समारब्धम् एतेनोपक्रमेण प्राशासनिकेतर चिकित्सालयेभ्यः औषधिरेषा सुलभायिष्यते प्रारम्भिक स्तरे एतस्याः वितरणं महानगरेभ्यः बृहदनगरेभ्यश्च भविष्यति तदनन्तरं देशस्य अन्य स्थानेभ्यश्च वितरणं प्रारब्धं करिष्यते औषधिरेषा
2DGTM इति नामना विक्रिष्यते। प्रत्येकस्याः कूप्याः कृते अधिकतमा मूल्यराशिः 90-900 मितान्विका वर्तते। प्राशासनिक संस्थानेभ्यः न्यून मूल्यराशौ एषा सुलभा भविष्यति। उपक्रमेण अनेन औषधेः अस्याः उत्पादनं रक्षा अनुसंधान विकास संगठनस्य नाभिकीय संस्थानस्य एवंच संबद्ध विज्ञान संस्थानस्य साहाय्येन कृतं वर्तते। औषधेरस्याः उपयोगः कोविड संक्रमित जनेभ्यश्च करिष्यते। एतस्याः आपात उपयोगस्य अनुमतिः विगते मासे एव प्रदत्ता आसीत्। प्रियाः श्रोतारः, संस्कृत वार्तायाः संस्करणमिदं इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयं आकाशवाण्याः अन्तर्जालपटले www.newsonair.com इत्यत्र अपि च न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि समुपलब्धो भविष्यति। रक्षामन्त्रिणा राजनाथसिंहेन सीममार्ग संगठनेन अष्टराज्येषु निर्मितानां 63 सेतूनां उद्घाटनं विहितम्। रक्षामन्त्री राजनाथसिंहः सीमदेशैः सह वार्तामाध्यमेन विवादसमाधानस्य उपायं सबलं प्रतिपादितवान्। लद्दाखप्रदेशात् अखिलेऽपि देशे 63 सेतून् राष्ट्राय समर्प्य श्रीराजनाथसिंहेन सीमदेशाः अनधिकृतचेष्टायै सञ्चेतिताः। श्रीराजनाथ सिंहेन अद्य पूर्वी लद्दाखस्य कुंजन ग्रामात् दृश्य श्रव्य प्रांतर्जालीय माध्यमेन 63 सेतूनां उद्घाटनं कृतम्। श्रीसिंहः देशस्य अष्टराज्येषु सीम मार्ग संघटनेन BRO इत्यनेन निर्मितानां सेतूनां उद्घाटनं कृतवान्। आकाशवाण्याः संवाददातुः अनुसारेण सेतुषु 11 सेतवः लद्दाखे, 4 जम्मू कश्मीरे, 3 हिमाचल प्रदेशे, 6 उत्तराखण्डे, 8 सिक्किमे, 39 अरुणाचल प्रदेशे, 1 नागालैंडे, 1 मणिपुरे निर्मिताः सन्ति। सीम मार्ग संघटनेन एतेषां सेतूनां निर्माणे अद्यतन प्रविधेः उपयोगो कृतः। एतत् रूपेण सुदृढाः सन्ति यत् भारयुतानि वाहनानि सरलतया एव एतेष्वपरि संचालयितुं शक्यन्ते। सेतूनां निर्माणेन सशस्त्रबलैः सह सामान्याः जनाश्चापि लाभान्विताः भविष्यन्ति। विश्वस्य सर्वश्रेष्ठेषु 100 चिकित्सकीय महाविद्यालयेषु भारतस्य 6 महाविद्यालयाः सम्मिलिताः सन्ति। केन्द्रीय मन्त्री प्रकाश जावडेकरः प्रसन्नतां प्रकटितवान् यत् भारतस्य 6 चिकित्सकीय महाविद्यालयाः वर्षेऽस्मिन् विश्वस्य 100 सर्वश्रेष्ठेषु महाविद्यालयेषु सूचीबद्धाः कृताः सन्ति। श्री जावडेकरेण ट्वीट माध्यमेन विज्ञापितं यत् नवदेहली स्थितं अखिल भारतीय आयुर्विज्ञान संस्थानं एम्स इति सूच्याम् अस्यां 23 स्थाने प्रतिष्ठितम्। सूच्यामस्यां पुणे स्थितं आर्म्ड फोर्सेस चिकित्सकीय महाविद्यालय AFMC इति 34वें स्थानं समधिगतवत्। सममेव फोर्सेज चिकित्सकीय महाविद्यालय CMC वेल्लोर, JIPMEIR पाण्डिचेरी, चिकित्सकीय महाविद्यालय चेन्नई एवंच IMS बनारस हिंदू विश्वविद्यालय अपि एतस्यां सूच्यां सम्मिलिताः सन्ति। श्री जावडेकरेण भणितं यत् प्रधानमन्त्रिणः नरेन्द्र मोदिनः नेतृत्वे भारतं स्वास्थ्य सम्बद्ध आधारभूत संरचनायाः दिशि अग्रे संवर्धितं सुस्थापितं च। केन्द्रीय मन्त्री पुनः वारं प्रसन्नतां प्रकटितवान् यत् भारतस्य एते 6 चिकित्सकीय महाविद्यालयाः वर्षेऽस्मिन् विश्वस्य 100 सर्वश्रेष्ठेषु महाविद्यालयेषु सूचीबद्धाः कृताः सन्ति। श्री जावडेकरेण ट्वीट माध्यमेन विज्ञापितं यत् एते महाविद्यालयाः अस्मिन् वर्षे विश्वस्य सर्वश्रेष्ठेषु 100 चिकित्सकीय महाविद्यालयेषु सम्मिलिताः कृताः सन्ति इति वार्ताः।